अथ अयोध्याकाण्डः प्रथमः सर्गः रामाभिषेकव्यवसायः। गच्छतामातुलकुलं भरतेन महात्मना शत्रुघ्नो नित्यशत्रुघ्नो नीतः प्रीतिपुरस्कृतः स तत्र निवसद्भ्रात्रा सह सत्कारसत्कृतः मातुलेनाश्वपतिना पुत्रस्नेहेन लालितः तत्रापि निवसन्तौ तौ तर्प्यमाणौ च कामतः भ्रातरौ स्मरतां वीरौ वृद्धं दशरथं नृपं राजापितो महातेजाः सस्मारप्रेषितौ सुतौ उभौ भरतशत्रुघ्नौ महेन्द्रवर्णोपमौ सर्व एव तु तस्येष्टाश्चत्वारपुरुषर्षभाः स्वशरीराद्विनिर्वृत्ताश्चत्वार इव बाहवः तेषामपि महातेजा रामो रतिकरः पितुः स्वयंभूरिव भूतानां बभूव गुणवत्तरः स हि देवैरुदीर्णस्य रावणस्य वधार्थिभिः अर्थितो मानुषे लोके जज्ञे विष्णुः सनातनः कौसल्याशुशुभे तेन पुत्रेणामिततेजसा यथा वरेण देवानामदितिर्वज्रपाणिना स हि वीर्योपपन्नश्च रूपवाननसूयकः भूमामनुपमः सूनुर्गुणैर्दशरथोपमः स तु नित्यं प्रशान्तात्मा मृदुपूर्वं च भाषते उच्यमानोऽपि परुषं नोत्तरं प्रतिपद्यते कथञ्चिदुपकारेण कृतेनैकेन तुश्रुति न स्मरत्यपकाराणां शतमप्यात्मवत्या शीलवृद्धैर्ज्ञानवृद्धैर्वयोवृद्धैश्च सज्जनैः कथयान्नास्तवै नित्यमस्त्रयोग्यान्तरेष्वपि बुद्धिमान् मधुराभाषी पूर्वभाषी प्रियं वदः वीर्यवान्न च वीर्येण महतास्वेन विस्मितः न चानृतकथो विद्वान् वृद्धानां प्रतिपूजकः अनुरक्तः प्रजाभिश्च प्रजाश्चाप्यनुरञ्जते सानुक्रोशोजितक्रोधो ब्राह्मणप्रतिपूजकः दीनानुकम्पी धर्मज्ञो नित्यं प्रग्रहवान् शुचिः कुलोचितमतिः क्षात्रं धर्मं स्वं बहुमन्यते मन्यते परया कीर्त्या महत्स्वर्गफलं ततः नाश्रेयसि रतो यश्च न विरुद्धकथारुचिः उत्तरोत्तरयुक्तीनां वक्ता वाचस्पतिर्यथा आरोगस्तरणो वाग्मी वपुष्मान् देशकालवित् लोके पुरुषसारज्ञः साधुरेको विनिर्मितः स तु श्रेष्ठगुणैर्युक्तः प्रजानां पार्थिवात्मजः बहिश्चर इव प्राणो बभूव गुणतः प्रियः सम्यग्विद्यावृतस्नातो यथावत्साङ्गवेदवित् ईश्वस्त्रे च पितुः श्रेष्ठो बभूव भरताग्रजः कल्याणाभिजनः साधुरदीनः सत्यवाग्रजुः वृद्ध्यैरपि विनीतश्च द्विजैर्धर्मार्थदर्शिभिः धर्मार्थकामतत्त्वज्ञस्मृतिमान् प्रतिभानवान् लौकिके समयाचारे कृतकल्पो विशारदः निभृतः संवृताकारो गुप्तमन्त्रः सहायवान् अमोघक्रोधहर्षश्च त्यागसङ्ग्रहकालवित् दृढभक्तिस्थिरप्रज्ञो नासद्ग्राही न दुर्वचाः निस्त्रन्द्रिरप्रमत्तश्च स्वदोषपरदोषवित् शास्त्रज्ञश्च कृतज्ञश्च पुरुषान्तरको विदः यः प्रग्रहानुग्रहयोर्यथा न्यायं विचक्षणः सत्सङ्ग्रहप्रग्रहणे स्थानविन्निग्रहस्य च आयकर्मण्युपायज्ञः सन्दृष्टव्यवकर्मवित् शैष्ठ्यं शास्त्रसमूहेषु प्राप्तो व्यामिश्रकेषु च अर्थधर्मौ च सङ्गृह्य सुखतन्त्रो च लालसः वैहारिकाणां शिल्पानां विज्ञातार्थविभागवित् आरोहे विनये चैव युक्तो वारणवाजिनां धनुर्वेदविदां श्रेष्ठो लोके तिरथसम्मतः अभियाता प्रहर्ता च सेनानयविशारदः अप्रधृष्यश्च सङ्ग्रामे क्रुद्धैरपि सुरासुरैः अनसूयोजितक्रोधो न दृप्तो न च मत्सरी न चावमन्ता भूतानां न च कालवशानुगः एवं श्रेष्ठगुणैर्युक्तः प्रजानां पार्थिवात्मजः समन्तितस्त्रिषु लोकेषु वसुधाया क्षमागुणैः बुद्ध्या बृहस्पतेस्तुल्यो वीर्येणापि शचीपतेः तथा सर्वप्रजाकान्तैः प्रीतिसञ्जननैः पितुः गुणैर्विरुरुचे रामो दीप्तः सूर्य इवांशुभिः तमेवं वृत्तसम्पन्नम् अप्रधृष्य पराक्रमं लोकपालोपमं नाथमकामयत मेदिनी एतैस्तु बहुभिर्युक्तं गुणैरनुपमैः सुदं दृष्ट्वा दशरथो राजा चक्रे चिन्तां परन्तपा अथ राज्ञो बभूवैवं वृद्धस्य चिरजीविनः प्रीतिरेषा कथं रामो राजा स्यान्मयि जीवति
एषाख्यस्य परा प्रीतिर्हृदि सम्परिवर्तते कदा नाम सुतं द्रक्ष्याम्यभिषिक्तामहं प्रियं वृद्धिकामो हि लोकस्य सर्वभूतानुकम्पनः मत्तः प्रियतरो लोके पर्जन्य इव वृष्टिमान् यमशक्रसमो वीर्ये बृहस्पतिसमो मतौ महीधरसमो धृत्यां मत्तश्च गुणवत्तरः महीमहमिमां कृत्स्नामादितिष्ठन्तमात्मजम् अनेन वयसा दृष्ट्वा यथा स्वर्गमवाप्नुयाम् इत्येतैर्विविधैस्तैस्तैरनपार्थिवदुर्लभैः शिष्टैरपरिमेयैश्च लोके लोकोत्तरैर्गुणैः तं समीक्ष्य महाराज युक्तं समुदितैः शुभैः निश्चित्य सचिवैः सार्धं युवराजममन्यत दिव्यन्तरिक्षे भूमौ च घोरमुत्पातजं भयं सञ्चचक्षे च मेधावी शरीरे चात्मनो जरां पूर्णचन्द्राननस्थाय शोकापनुदमात्मनः लोके रामस्य बुबुधे सम्प्रियत्वं महात्मनः आत्मनश्च प्रजानाञ्च श्रेयसे च प्रियेण च प्राप्तकाले स धर्मात्मा भक्त्या त्वरितवान् नृपः नानानगरवस्ताव्यान् पृथग् जानपदानपि समानिनाय मेदिन्याः प्रधानान् पृथिवीपतीन् तान् वेश्मनानाभरणैर्यथार्हं प्रतिपूजितान् ददर्शालङ्कृतो राजा प्रजापतिरिव प्रजाः न तु कैकेयीराजानं जनकञ्चनराधिपः त्वरया चानयामास पश्चात्तौ श्रेष्ठतः प्रियम् अथोपविष्टे नृपतौ तस्मिन् परबलार्दने ततः प्रविविशोशेषा राजानो लोकसम्मताः अथ राज्ञा वितीर्णेषु विविधेष्वासनेषु च राजानमेवाभिमुखा निषेधुर्नयकोविदाः सलब्धमानैर्विनयान्वितैर्नृपैः पुरालयैर्जानपदैश्च मानवैः उपोपविष्टे नृपतिः वृतो बभौ सहस्रचक्षुर्भगवानिवामरैः इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे रामाभिषेकव्यवसायो नाम प्रथमः सर्गः।